श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे पञ्चसप्ततितमः सर्गः। ततो ब्रवीन्महातेजाः सुग्रीवो वानराधिपः अर्थ्यं विज्ञापयंश्चापि हनूमन्तम् इदं वचः। यतो हतः कुम्भकर्णः कुमाराश्च निषोदिताः नेदानीम् उपनिर्हारं रावणो दातुमर्हति। ये ये महाबलाः सन्ति लघवश्च प्लवङ्गमाः लङ्काम् अभ्युत्पतन्त्वाशु गृह्योल्काः प्लवगर्षभाः। हरयो हरिसङ्काशाः प्रदग्धुं रावणालयम् ततोस्तङ्गत आदित्ये रौद्रे तस्मिन्निशामुखे लङ्काम् अभिमुखाः सोल्काः जग्मुस्ते प्लवगर्षभाः। उल्काहस्तैर्हरिगणैः सर्वतः समभिद्रुताः आरक्षस्था विरूपाक्षाः सहसा विप्रदुद्रुः। गोपुराट्टप्रतोळीषु चर्यासु विविधासु च प्रासादेषु च संहृष्टाः ससृजुस्ते हुताशनम्। तेषां गृहसहस्राणि ददाह हुतभुक्तदा प्रासादाः पर्वताकाराः पतन्ति धरणीतले। अगरुः दह्यते तत्र वरञ्च हरिचन्दनम् मौक्तिकामणयः स्निग्धाः वज्रं चापि प्रवाळकम् क्षौमञ्च दह्यते तत्र कौसेयं चापि शोभनम्। आविकं विविधं चौर्णं काञ्चनं भाण्डमायुधं नानाविकृतसंस्थानं वाजिभाण्डपरिच्छदौ। गजग्रैवेयकक्ष्याश्च रथभाण्डाश्च संस्कृताः तनुत्राणि च योधानां हस्त्यश्वानां च वर्म च। खड्गाधनूंषि ज्याबाणाः तोमराङ्कुशशक्तयः रोमजं वालजं चर्म व्याघ्रजं चाण्डजं बहु मुक्तामणिविचित्रांश्च प्रासादांश्च समन्ततः विविधान् अस्त्रसंयोगान् अग्निर्दहति तत्र वै। नानाविधान् गृहच्छन्दान् ददाह हुतभुक्तदा आवासान् राक्षसानां च सर्वेषां गृहगर्धिनाम्। हेमचित्रतनुत्राणां स्रग्धमाम्बरधारिणां सीधुपानचलाक्षाणां मदविह्वलगामिनाम्। कान्तालम्बितवस्त्राणां शत्रुसञ्जातमन्युनां गदाशूलासिहस्तानां खादतां पिबतामपि। शयनेषु महार्हेषु प्रसुप्तानां प्रियैः सह त्रस्तानां गच्छतां तूर्णं पुत्रान् आदाय सर्वतः।
तेषां शतसहस्राणि तदा लङ्कानिवासिनाम् अदहत् पावकस्तत्र जज्वाल च पुनः पुनः सारवन्ति महार्हाणि गम्भीरगुणवन्ति च हेमचन्द्रार्धचन्द्राणि चन्द्रशालोन्नतानि च रत्नचित्रगवाक्षाणि साधिष्ठानानि सर्वशः मणिविद्रुमचित्राणि स्पृशन्तीव दिवाकरम् क्रौञ्चबर्हिणवीणानां भूषणानां च निस्वनैः नादितान्यचलाभानि वेश्मान्यग्निर्ददाह सः ज्वलनेन परीतानि तोरणानि चकाशिरे विद्युद्भिरिव नद्धानि मेघजालानि घर्मगे ज्वलनेन परीतानि निपेतुर्भवनान्यथा वज्रिवज्रहतानीव शिखराणि महागिरेः विमानेषु प्रसुप्ताश्च दह्यमाना वराङ्गनाः त्यक्ताभरणसर्वाङ्गाः हा हेत्युच्चैर्विचुक्रुषुः तानि निर्दह्यमानानि दूरतः प्रचकाशिरे हिमवच्छिखराणीव दीप्तौषधिवनानि च हर्म्याग्रैर्दह्यमानैश्च ज्वालाप्रज्वलितैरपि रात्रौ सा दृश्यते लङ्का पुष्पितैरिव किंशुकैः हस्त्यध्यक्षैः गजैर्मुक्तैः मुक्तैश्च तुरगैरपि बभूव लङ्कालोकान्ते भ्रान्तग्राह इवार्णवः अश्वं मुक्तं गजो दृष्ट्वा क्वचिद्भीतोपसर्पति भीतो भीतं गजं दृष्ट्वा क्वचिदश्वो निवर्तते लङ्कायां दह्यमानायां शुशुभे समहार्णवः छायासंसक्तसलिलः लोहितोदयिवार्णवः सा बभूव मुहूर्तेन हरिभिर्दीपिता पुरी लोकस्यास्य क्षये घोरे प्रदीप्तेव वसुन्धरा नारीजनस्य धूमेन व्याप्तस्योच्चैर्विनेदुषः स्वनोज्ज्वलनतप्तस्य शुश्रुवे दशयोजनम् प्रदग्धकायान् अपरान् राक्षसान् निर्गतान् बहिः सहसाभ्युत्पतन्ति स्म हरयोऽथ युयुत्सवः उद्घुष्टं वानराणाञ्च राक्षसानाञ्च निस्वनः दिशो दश समुद्रञ्च पृथिवीं चान्वनादयत् विशल्यौ तु महात्मानौ तावुभौ रामलक्ष्मणौ असम्भ्रान्तौ जगृहतुः तदोभे धनुषीवरे ततो विस्फारयानस्य रामस्य धनुरुत्तमम् बभूव तुमुलः शब्दः राक्षसानां भयावहः अशोभत तदा रामः धनुर्विस्फारयन् महत्
भगवानिव संक्रुद्धः भवो वेदमयं धनुः उद्घुष्टं वानराणाञ्च राक्षसानाञ्च निस्वनं ज्याशब्दस्तावुभौ शब्दौ अतिरामस्य शुश्रुवे वानरोद्घुष्टघोषश्च राक्षसानाञ्च निस्वनः ज्याशब्दश्चापि रामस्य त्रयं व्याप्य दिशो दश तस्य कार्मुकमुक्तैश्च शरैस्तत्पुरगोपुरं कैलासशृङ्गप्रतिमं विकीर्णम् अपतद्भुवि ततो रामशरान् दृष्ट्वा विमानेषु गृहेषु च सन्नाहो राक्षसेन्द्राणां तुमुलः समपद्यत तेषां सन्नह्यमानानां सिंहनादं च कुर्वतां शर्वरी राक्षसेन्द्राणां रौद्रीव समपद्यत आदिष्टा वानरेन्द्रास्तु सुग्रीवेण महात्मना आसन्नद्वारमासाद्य युध्यध्वं प्लवगर्षभाः यश्च वो वितथं कुर्यात् तत्र तत्र ह्युपस्थितः स हन्तव्यो हि सम्प्लुत्य राजशासनदूषकः तेषु वानरमुख्येषु दीप्तोल्कोज्ज्वलपाणिषु स्थितेषु द्वारमासाद्य रावणं मन्युराविशत् तस्य जृम्भितविक्षेपात् व्यामिश्रा वै दिशो दश रूपवानिव रुद्रस्य मन्युर्गात्रेष्वदृश्यता स निकुम्भं च कुम्भं च कुम्भकर्णात्मजावुभौ प्रेषयामास संक्रुद्धः राक्षसैर्बहुभिः सह यूपाक्षः शोणिताक्षश्च प्रजङ्घः कम्पनस्तथा निर्ययुः कौम्भकर्णिभ्यां सह रावणशासनात् शशास चैव तान् सर्वान् राक्षसान् सुमहाबलान् नादयन् गच्छतात्रैव जयध्वं शीघ्रमेव च ततस्तु चोदितास्तेन राक्षसा ज्वलितायुधाः लङ्काया निर्ययुर्वीराः प्रणदन्तः पुनः पुनः रक्षसां भूषणस्थाभिः भाभिः स्वाभिश्च सर्वशः चक्रुस्ते सप्रभं व्योम हरयश्चाग्निभिः सह तत्र ताराधिपस्याभा ताराणाञ्च तथैव च तयोराभरणस्था च बलयोद्याम् अभासयन् चन्द्राभा भूषणाभा च गृहाणां ज्वलतां च भा हरिराक्षससैन्यानि भ्राजयामास सर्वतः तत्र चोर्ध्वं प्रदीप्तानां गृहाणां सागरः पुनः भाभिः संसक्तपातालः चलोर्मिः शुशुभेधिकम् पताकाध्वजसंसक्तम् उत्तमासि परश्वधम् भीमाश्वरथमातङ्गम् नानापत्तिसमाकुलम्
दीप्तशूलगदा खड्गप्रासतोमरकार्मुकम् तद्राक्षसबलं घोरं भीमविक्रमपौरुषम् ददृशे ज्वलितप्रासं किङ्किणीशतनादितं हेमजालाचितभुजं व्यामिश्रितपरश्वथं व्याघूर्णितमहाशस्त्रं बाणसंसक्तकार्मुकम् गन्धमाल्यमधूत्सेकसम्मोदितमहानिलं घोरं शूरजनाकीर्णं महाम्बुधरनिःश्वनम् तद्दृष्ट्वा बलमायान्तं राक्षसानां सुदारुणं सञ्चचालप्लवङ्गानां बलम् उच्चैर्ननाद च जिवेनाप्लुत्य च पुनः तद्बलं रक्षसां महत् अभ्ययात् प्रत्यरिबलं पतङ्गा इव पावकम् तेषां भुजपरामर्शव्यामृष्टपरिघाशने राक्षसानां बलं श्रेष्ठं भूयस्तरमशोभता तत्रोन्मत्ता इवोत्पेतुः हरयोऽथ युयुत्सवः तरुशैलैरभिघ्नन्तः मुष्टिभिश्च निशाचरान् तथैवापततां तेषां कपीनाम् असिभिः सितैः शिरांसि सहसा जह्रुः राक्षसा भीमदर्शनाः दशनैर्हृतकर्णाश्च मुष्टिनिष्कीर्णमस्तकाः शिलाप्रहारभग्नाङ्गाः विचेरुस्तत्र राक्षसाः तथैवाप्यपरे तेषां कपीनाम् अभिलक्षिताः प्रवीरान् अभितो जघ्नुः राक्षसानां तरस्विनाम् तथैवाप्यपरे तेषां कपीनाम् असिभिः सितैः हरिवीरान् निजघ्नुश्च घोररूपा निशाचराः घ्नन्तमन्यं जघानान्यः पातयन्तम् अपातयतु गर्हमाणं जगर्हेऽन्यः दशन्तम् अपरोदशतु देहीत्यन्यो ददात्यन्यः ददामीत्यपरः पुनः किं क्लेशयसि तिष्ठेति तत्रान्योन्यं बभाषिरे विप्रलम्बितवस्त्रं च विमुक्तकवचायुधं समुद्यतमहाप्रासं यष्टिशूलासि सङ्कुलम् प्रावर्ततमहारौद्रं युद्धं वानररक्षसां वानरान् दशसप्तेति राक्षसा जघ्नुराहवे राक्षसान् दशसप्तेति वानराश्चाभ्यपातयन् विस्रस्तकेशवसनं विध्वस्तकवचध्वजं बलं राक्षसमालम्ब्य वानराः पर्यवारयन् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 75तमः सर्गः।